इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य प्रयागराजे 5,500 कोटिरूप्यकाणां परियोजनानाम् उद्घाटनम् अकरोत्। प्रधानमन्त्री अवोचत् यत् आगामिनि वर्षे महाकुम्भस्य आयोजनम् एकतायाः तादृशः महायज्ञः भविष्यति यस्य चर्चा सम्पूर्णे विश्वे भविष्यति। लोकसभायाम् अद्य भारतीय संविधानस्य 75 वर्षपूर्तेः भव्ययात्रायां द्विदिवसीया विशेषचर्चा प्रारब्धा। विदेशमन्त्री डॉ एस जयशंकरः अवदत् आशास्यते यत् बांग्लादेशः राष्ट्रहितं निध्याय तादृशोपायान् करिष्यति येन अल्पसंख्यकाः तत्र सुरक्षिताः भवेयुः। राष्ट्रम् अद्य 2001 वर्षे दुरापादिते आतंकि आक्रमणकाले संसदः रक्षणार्थं स्वप्राणान् त्यक्तान् वीरान् प्रति श्रद्धाञ्जलिम् अर्पयति। अपि च तमिलनाडुराज्ये वर्षाकारणेन नैकेषु जनपदेषु जनजीवनं दुष्प्रभावितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् आगामिनि वर्षे महाकुम्भस्य आयोजनम् एकतायाः तादृशः महायज्ञः भविष्यति यस्य चर्चा सम्पूर्णे विश्वे भविष्यति। अद्य उत्तरप्रदेशस्य संगमनगर्याः प्रयागराजे एकां जनसभां सम्बोधयता प्रधानमन्त्रिणा महाकुम्भस्य औपचारिकोद्घाटनमपि कृतम्। अवधेयं यत् महाकुम्भः आगामिनः जनवरी मासस्य 13 दिनाङ्कात् आरभ्य फरवरी मासस्य 26 दिनाङ्कं यावत् भविष्यति। अत्रावसरे प्रधानमन्त्री 5,500 कोटिरूप्यकाणां परियोजनानाम् उद्घाटनम् अकरोत्। आगामिनि वर्षे महाकुम्भस्य आयोजनं देशस्य आध्यात्मिक सांस्कृतिक परिचयं नूतनशिखरं प्रतिनेष्यति। एक भारत श्रेष्ठ भारत इत्यस्य चर्चां विधाय श्रीमोदिना स्वच्छतायाः प्रतिबद्धता अपि प्रकटिता। कुंभ जैसे भव्य और दिव्य आयोजन को सफल बनाने में स्वच्छता की बहुत बड़ी भूमिका है। महाकुंभ की तैयारियों के लिए नमामि गंगे कार्यक्रम को तेजी से आगे बढ़ाया गया है। प्रयागराज शहर के सैनिटेशन और वेस्ट मैनेजमेंट पर फोकस किया गया है। लोगों को जागरूक करने के लिए गंगा दूत, गंगा प्रहरी और गंगा मित्रों की नियुक्ति की गई है। इस बार 15,000 से ज्यादा मेरे सफाई कर्मी कुंभ की स्वच्छता को संभालने वाले। प्रधानमन्त्रिणा कुंभ सहायक AI चैटबॉट इत्येतत् अपि लोकार्पितम्, येन तीर्थयात्रिणः कुंभ विषयकं विवरणं प्राप्स्यन्ते। अभी मैंने कुंभ सहायक चैटबॉट को लॉन्च किया है। पहली बार कुंभ आयोजन में AI आर्टिफिशियल इंटेलिजेंस और चैटबॉट का प्रयोग होगा। AI चैटबॉट 11 भारतीय भाषाओं में संवाद करने में सक्षम है। मेरा ये भी सुझाव है कि डेटा और टेक्नोलॉजी के इस संगम से ज्यादा लोगों को जोड़ा जाए। श्री मोदी अवदत् यत् इषमः कुम्भमेलापकं प्रौद्योगिकी AI इत्येतयोः संगमाय ज्ञास्यते। प्रधानमन्त्रिणा उक्तं यत् अस्य आयोजनस्य भव्य दिव्य सफलतायै अहं भवद्भ्यः सर्वेभ्यः शुभकामनाः यच्छामि। लोकसभायाम् अद्य भारतीय संविधानस्य 75 वर्षपूर्तेः भव्ययात्रायां द्विदिवसीया विशेषचर्चा प्रारब्धा। चर्चाया प्रारम्भं कुर्वन् रक्षामन्त्री राजनाथ सिंहः अवोचत् यत् भारतीय संविधानेन सामाजिकार्थिक राजनीतिक सांस्कृतिक जीवनस्य च समेऽपि पक्षाः स्वीकृत्य राष्ट्रनिर्माणस्य मार्गः प्रशस्तीकृतः। कि हमारा संविधान किसी एक पार्टी की देन नहीं है। भारत का संविधान भारत के लोगों के द्वारा भारत के विचारों के साथ भारत के मूल्यों के अनुरूप बनाया गया एक अनपैरेलल्ड ट्रांसफॉर्मेटिव यह डॉक्यूमेंट है। अध्यक्ष महोदय, जहां देश के शीर्ष पद को प्राप्त करने के लिए जन्म की पहचान मायने न रखती हो, यह है हमारा संविधान, जहां एक गरीब परिवार में जन्म लिया व्यक्ति भी प्रधानमंत्री बन सके।
तेन उक्तं यत् संविधानं देशस्य सांस्कृतिक मूल्यानाम् अभिव्यक्तिरस्ति। विदेशमन्त्री डॉ एस जयशंकरः अवदत् आशास्यते यत् बांग्लादेशः राष्ट्रहितं निध्याय तादृशोपायान् करिष्यति येन अल्पसंख्यकाः तत्र सुरक्षिताः भवेयुः। अद्य लोकसभायां पूरकप्रश्नस्य उत्तरे डॉ जयशंकरेण उक्तं यत् बांग्लादेशे अल्पसंख्यकेषु नैकानि आक्रमणानि चिन्ताविषयकानि वर्तन्ते। अथ च भारतेन बांग्लादेशस्य अधिकारिणां ध्यानम् अस्मिन् प्रकरणे आकृष्टम्। अपि च उक्तं यत् अस्मिन् सम्बन्धे विदेशसचिवेन सद्य एव ढाका यात्रा कृता। विदेशमन्त्रिणा प्रोक्तं यत् बांग्लादेशे भारतस्य साहाय्येन विकासपरियोजनानां भद्रम् ऐतिह्यं वर्तते। अमुना आशा प्रकटिता यत् बांग्लादेशे नूतनशासनं परस्परं लाभप्रदं स्थिरं सम्बन्धं च सुनिश्चेष्यति। 2001 वर्षे अद्यैव दुरापादिते आतंकी आक्रमणकाले संसदः रक्षणार्थं स्वप्राणान् त्यक्तान् वीरान् प्रति अद्य समग्रं राष्ट्रं तेभ्यः वीरसैनिकेभ्यः श्रद्धाञ्जलिम् अर्पयति। भयोत्पादक आक्रमणे 8 सुरक्षाकर्मिणः हुतात्माः अभवन्। हुतात्मान् संस्मृत्य राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमन्त्री नरेन्द्र मोदी च उक्तवन्तः यत् तेषां वीरतायाः निःस्वार्थसेवायाः च कृते देशः सर्वदा कृतज्ञो वर्तते इति। निजसन्देशे राष्ट्रपतिः आतङ्कवादात् निवारणार्थं भारतस्य अविचलं सङ्कल्पं प्रत्यावर्तयत्। तथा च आतङ्कवादस्य विरुद्धं राष्ट्रम् एकीकृतं वर्तते इति अवधानं दत्तवती। उपराष्ट्रपतिः जगदीप धनखड़ः, लोकसभाध्यक्षः ओम बिरलाः, प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीय गृहमन्त्री अमित शाह च अद्य प्रातः नवदिल्ल्यां संसद भवन परिसरे हुतात्मानः प्रति पुष्पाञ्जलिम् अर्पितवन्तः। पश्चात् स्वकीये सन्देशे प्रधानमन्त्रिणा निगदितं यत् हुतात्मानां त्यागः राष्ट्रं सर्वदा प्रेरयिष्यति इति। लोकसभायां राज्यसभायां च सदस्याः वीरसुरक्षाकर्मिणां सम्मानार्थं मौनम् अपि आचरितवन्तः। राज्यसभायाः सभापतिः जगदीप धनखड़ः अवदत् यत् भयोत्पादकेभ्यः दुर्भावनापूर्ण दुष्टयोजनां निष्फलीकर्तुं सुरक्षाकर्मिणां दृढं शौर्यम् आसीत् इति। अध्यक्षः ओम बिरलाः अवदत् यत् अस्य दुःखस्य आक्रमणस्य 23तमवर्षपूर्तौ सदनमेतत् आतङ्कवादं विरुध्य दृढतया सङ्कल्पं पुनरुद्घाटयति इति। यदा लोकसभायाः कार्याचरणं समारब्धं तावत् अध्यक्षेण ओम बिरला इत्यनेन कथितं यत् अस्मिन्नेव दिने संसदः सुरक्षाकर्मिणः अनुकरणीय वीरतायाः साहसस्य च परिचयं दत्त्वा आतङ्किनां प्रयासं विफलं कृतवन्तः। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। छत्तीसगढ़राज्ये अद्य बीजापुर जनपदस्य बसगुड़ा क्षेत्रे सुरक्षाबलैः सह जाते संघर्षे 2 माओवादिनौ व्यापादितौ। बांग्लादेशे चटगांवस्थितेन न्यायालयेन हिन्दूपुजारिणः चिन्मय कृष्णादासस्य प्रतिभूतये सर्वोच्चन्यायालयस्य वरिष्ठाधिवक्तुः याचिका स्वीकृता। परं न्यायाधीशेन याचिकायै शीघ्रं वादश्रवणस्य अनुमतिः नैव प्रदत्ता। तमिलनाडुराज्ये वर्षाकारणेन नैकेषु जनपदेषु जनजीवनं दुष्प्रभावितम्। तिरुनेलवेली, तिरुवल्लूर, कुड्डालोर, तेनकासी, तंजावुरेषु अथ च अन्यक्षेत्रेषु प्रबला वृष्टिः सञ्जाता। ओरियालूर स्थले जलौघस्थितौ शिशुं समेत्य 7 जनानां जीवनं संरक्षितम्। बैडमिण्टन प्रतिस्पर्धायां त्रासिजौली गायत्री गोपीचन्द्रयोः भारतीययुगलं चीनदेशस्य हांगचौ नगरे प्राचाल्यमानायां महिलानां BWF वर्ल्ड टूर प्रतिस्पर्धायां जापानदेशीयेन युगलेन पराजयं स्वीकृतवत् इति वार्ताः।